नमस्ते। महाराष्ट्र चैनल मध्ये सर्वेषां स्वागतं। साप्ताहिक वार्ताः श्रूयन्तां। प्रवाचकः निखिल बडवे। मुख्यवार्ता: श्री नरेंद्र मोदी वर्यः तृतीयवारं प्रधानमन्त्रीरूपेण शपथग्रहणं कृतवान्। श्री प्रेमसिंह तमाङ्गः सिक्किमस्य मुख्यमन्त्रिपदे शपथः अंगीकृतवान्। एन चंद्रबाबू नायडू बुधवासरे कृष्णमण्डलस्य गन्नावरमे शपथग्रहणं स्वीकृतवान्। जम्मूकश्मीरस्य रायचीन जनपदे सुरक्षाबलैः अन्तर्गताः अन्वेषणाय सघनमन्वेषणम् आरब्धम्। ऋतुविज्ञानविभागेन गोवा, महाराष्ट्र, कर्णाटक राज्येषु वृष्टिः बहुत्र अभवत्। 2020 क्रिकेट विश्वकपः भारतदलेन पाकिस्तानदलं पराजितवान्। इदानीं वार्ताः विस्तारेण। राष्ट्रपति द्रौपदी मुर्मू गतसप्ताहे राष्ट्रपतिभवने आयोजिते कार्यक्रमे नूतनमन्त्रिपरिषदः सदस्यैः सह पन्तप्रधानपदस्य गोपनीयतायाः च शपथग्रहणं कारितवती। शपथग्रहणसमारोहे 30 मन्त्रिमण्डलस्य मन्त्रिणः, 5 स्वतन्त्रभारः राज्यमन्त्रिणः, 36 राज्यमन्त्रिणः च शपथं गृहीतवन्तः। प्रेमसिंहतमाङ्गः सिक्किमस्य द्वितीयवारं मुख्यमन्त्रिपदस्य प्रतिज्ञां स्वीकृतवान्। एन चंद्रबाबू नायडू बुधवासरे कृष्णमण्डलस्य गन्नावरमे शपथं स्वीकृतवान्। तदा प्रधानमन्त्री नरेंद्र मोदी वर्यः, राज्यपाल एस अब्दुल नाजीरः तथा च अन्यदेशस्य अनेकाः प्रमुखाः गण्यमानाः उपस्थिताः आसन्। सानिया मिर्जा स्वस्य बायोपिक इत्यस्मिन् चलच्चित्रे अभिनयं करिष्यति। गतसप्ताहे राजस्थानस्य तापमात्रा प्रथमवारं वर्धिता। राजस्थानस्य कोटानगरे 21 नागरिकाः प्रबलग्रीष्मतापेन मृताः। कोटानगरे तापमात्राः 48 डिग्री वर्धिताः। महाराष्ट्रे सेनाशाखयोः मध्ये नेतॄणां दिशापरिवर्तनम्। केन्द्रीयप्रशासनं प्रधानमन्त्री आवासयोजनायाः अन्तर्गतम् आवासस्य आवश्यकता सम्पूर्णये गृहाणां निर्माणार्थं 3 कोटि अधिकग्रामीणनगरीयः गृहेभ्यः सहायतां प्रदास्यति। इटलीदेशे G7 इत्यस्य आतिथ्यं भवति, परन्तु सऊदी अरबस्य युवराजस्य उपस्थितिः विशेषाः भविष्यति। विश्वविद्यालय अनुदानयोगेन UGC उच्चशिक्षणसंस्थानेषु आगामि शैक्षणिकसत्रात् छात्रेभ्यः एकस्मिन् वर्षे 2 वारं प्रवेशम् अनुमतिं दातुं नीतिगतः निर्णयः स्वीकृतः। प्रधानमन्त्री नरेंद्र मोदी वर्यः इटलीदेशे G7 शिखरसम्मेलने सम्बोधितवान्। तत्र द्विपक्षीय रक्षासुरक्षा सहकार्यविषये चर्चां कृत्वा रक्षा औद्योगिकसहकार्यम् अधिकं वर्धयिष्यति इति आशा प्रकटितवन्तौ। इदानीं सोलापुरजनपदस्य वार्ताः। अद्य तथा श्वः दिनाङ्क 15 तथा 16 जून सकाळ इत्यत्र विद्याशैक्षणिकसङ्घटनं भवति। तत्र अनेकाः शैक्षणिकसंस्थायाः सहभागिवन्तः। 15 जूनः सर्वत्र नूतनशैक्षणिकवर्षस्य आरम्भः जातः। शिशुकटः तः 10वी-12वी कक्षापर्यन्तं सर्वे छात्राः उत्साहे प्रशालायाः आरम्भे उपस्थितः आसन्। सोलापुरशहरस्य हरिवै देवकरण प्रशालायाः मध्ये 1978 वर्षस्य पुरातनछात्राः वृक्षारोपणं कृतवन्तौ। तदा झाडे लावा झाडे जगवा इति फलकस्य अनावरणं कृतवान्। तथा प्रशालायाः मुख्याध्यापिका स्मिता क्षीरसागर महोदया तथा सर्वे पर्यवेक्षकैः सह सर्वे शिक्षकाः नूतनां छात्राणां पाटलपुष्पै दत्वा स्वागतं कृतवन्तौ। तथा च 5वी कक्षायाः छात्राणां कृते नूतनपुस्तकान् दत्तवान्। पोस्टकार्यालये
25 जनाः रक्तदानं कृतवन्तौ। रक्तदानं श्रेष्ठदानम् अस्ति। संस्कृतभारती पश्चिममहाराष्ट्रप्रान्ततः 14 जूनतः 14 जुलैपर्यन्तं संस्कृतसम्भाषणशिबिरम् अभियानं प्रचलति। तदा सर्वत्र संस्कृतशिबिराणि भविष्यन्ति। पश्चिममहाराष्ट्रे पुणे, सोलापुर, सातारा, सांगली, कोल्हापुर, नगर, नाशिक इत्यत्र संस्कृतशिबिराणि भविष्यन्ति। सोलापुर नगरे अपि शिबिराणाम् आयोजनं भविष्यति। एकं शिबिरं 14 जूनतः 24 जूनपर्यन्तम् अस्ति, तथा च अन्य 18 जूनतः 28 जूनपर्यन्तं द्वितीयशिबिरं भविष्यति। जनपदे 16 सर्कारी वसतिगृहे छात्राणां कृते प्रवेशः प्रारम्भः। स्वामी समर्थ अन्नछत्रमण्डलस्य पालखी परिक्रमा पूर्णं कृत्वा अक्कलकोट स्थाने प्रविष्टः। तदा पालखीः 6 मासे 10,000 प्रवासः कृतवान्। साहित्य अकादम्याः 2024 पुरस्कारः जाहिरः। मराठीलेखकः भारत ससाणे तथा बालसाहित्यपुरस्कारः देविदास सौदागरः घोषितः। इदानीं वृष्टिवार्ताः। महाराष्ट्रे सर्वत्र वृष्टिः भविष्यति। गतसप्ताहे वृष्टिकारणात् सर्वत्र जलमयः अभवत्। सोलापुर जनपदे अपि वृष्टिः सर्वत्र अभवत्। वृष्टिकारणात् सर्वत्र जलमयः अभवत्। इदानीं क्रीडावृत्तः। शनिवासरे 20-20 क्रिकेट विश्वचषक स्पर्धायाः मध्ये भारत तथा केनडा क्रीडाः भविष्यति। अन्य एकस्मिन् क्रीडामध्ये इंग्लैंड दलेन विजयः प्राप्तवान्। साप्ताहिकवार्ताः पूर्णताम्। धन्यवादः। पुनर्सप्ताहे पुनर्मिलामः। धन्यवादः।